नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्धाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमहादेवाय नमः। हरों हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमः त्रेबुधाय च दूरे बुधाय च नमः हन्त्रे च हनियसे च नमः वृक्षेभ्य हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च गोल्याय च नमः पार्ग्याय च भार्ग्याय च नमः पुत्रनाय चोत्रनाय च नमः आचार्याय चालाद्याय च नमः शिष्याय च भेन्याय च नमः गत्याय च प्रभाष्याय च हिरण्याय च प्रवृत्त्याय च मुख्यकुंशलाय च क्षेणाय च मुखवद्राय वृत्तिकाय च नमो भोष्ट्याय च वृत्याय च नमस्तर्प्याय च गेत्याय च नमकाट्याय पुरेष्ठाय च नमो कृतिज्ञाय च वेष्ट्याय च मपाकं सव्याय च रजस्याय च नमसुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च